हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। ओम श्री गुरुभ्यो नमः। ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ प्रथमोऽध्याय अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं न्यूनं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमा अर्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दुष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैभश्च नरपुङ्गवः युधामन्यश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एवं महारथः। अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमा नायका मम सैन्यस्य संख्यातं तां ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तिश्चैव च अन्ये च बहवः शूरा मदत्यक्तजीविता नानाशस्त्रप्रहरणा सर्वे युद्धविशारदाः। तस्य अपर्याप्तं तदस्माकं बलं भीमाभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिता भीष्ममेवाभिवक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जयनं हर्षं कुरु वृद्धपितामहः सिंहनादं विनद्योच्चै शङ्खं दद्मो पृथः पवान्। ततः शङ्खाश्च भैर्याश्च पणवाणकगोमुखा सहसैवाभ्यहन्यन्ता शब्दस्तु मूलोऽभवत्। ततः श्वेतैर्हयैर्युक्ते महति सन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यो शङ्खो प्रदद्मतुः। पाञ्चजन्यं ऋषिकेश देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषो मणिपुष्पकौ काश्यश्च परमेश्वासा शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वश्च पृथिवीपते सौभद्रश्च महाबाहो शङ्खं दद्मो पृथक् पृथक्। प्रघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यानुनादयन्। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्धं व्यपाण्डवः। ऋषिकेशं तदा वाक्या निदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युता यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थिता खैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं यतेऽत्रे समागता। धार्तराष्ट्रस्य दुर्बुद्धे युधे प्रियचिकीर्षवः। सञ्जय उवाच एवमुक्ता ऋषिकेशा गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां समईक्षिताम्। उवाच पार्थ पश्येतां समवेतां कुरुनिति तत्र पश्य स्थितान् पार्थ पितॄन् च पितामहान्
आचार्यान् भातृलान् भातॄन् पुत्रान् पौत्रांसि किं सदा शशुरान् सुहृदश्चैव सेनयोरुपयोरपि तान् समीक्षेत कौन्तेय सर्वान् बन्धूनवस्थिता कृपया परयाविष्टा निषीदन्निवमब्रवीत् दृष्ट्वे स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशिष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्कृते अस्तात् त्वक्चैव परिदह्यते न च शक्नोमि वस्तातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं वो भर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगा सुखानि च तैमेव स्थिता युद्धे प्राणास्त्यक्त्वा धनानि च आचार्यः पितरः पुत्रा तथैव च पितामहः मातुला श्वशुरा पौत्रा शाला सम्बन्धिनस्तदा एतान् न हन्तुमिच्छामि नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नु मही कृते नियत्य धार्तराष्ट्राणां का प्रीतिस्य जनार्दन पापमेवाश्रयेदस्मान् हत्वेतानाततायिनः तस्मान्नारा वयं हन्तुं धार्तराष्ट्रान् सबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपेतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कुलक्षये प्रणश्यन्ति कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं मित्रद्रोहे च प्रपश्यन्ति जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातना धर्मे नष्टे कुलं कृष्णा अधर्मा अभिभवित उत अधर्माभिभवात् कृष्णा प्रदुष्यन्ति कुलस्त्रियः स्त्री तु दुष्टास्तु वा श्रेया जायते वर्णसङ्करः संकरो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डूनकक्रियः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्मः कुलधर्माश्च शाश्वता उत्साह कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यता यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्यु तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्तार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सचरं चापं शोकसंविघ्नमानसः ॐ तत्सत् इति श्रीभगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे